सूरमुस्रजस्वसा रोजामजस्पतिम् महामिन्दुम् महीयुवाः पवमानरुचा देवो देवेभ्यस्परि विश्वावसून्यावीश आपवमानसुष्टुतिम् वृष्टिम् देवेभ्यो दुवाः इषेपवस्वसंयतम् वृषाह्यसि भानुना आद्यमन्तम् पाहवामहे पवमानस्वाध्याः आपवमत्वसुवीर्यम् मन्दमानस्वायुध इहोऽश्विन्दवागहि यदद्भिः पारिषिच्यसे मृज्यमानो गभस्त्योः दृढा सधस्थमश्नुषे रसोमायव्यश्ववत्पवमानाय गायत महे सहस्रचक्षसे यस्य वर्णम् मधुश्च्युतम् हरिम् हिन्वन्द्यद्रिभिः इन्दुमिन्द्राय पीतये तस्य ते वाजिनो वयम् विश्वाधनानि जग्जुषाः सखित्वमावृणीमहे विशापवस्वधारया मरुत्वते च मत्सरः विश्वादधा नवोजसा ततन्त्वा धर्तारमोऽन्यो पवमानस्वर्दृशम् हिन्द्वे वाजेषु वाजिनम् अयाचित्तो विपानया हरिः पवस्वधारया ऋजम् वाजेषु चोदय आनागिन्दो महीमिषम् पवस्व विश्वदर्शतः अस्मभ्यम् सोमगातुवित् आकलशा अनोषतेन्दो धाराभिरोजसा इन्द्रस्य पीतये विश यस्य ते मध्यम् रसम् तीव्रम् दुहन्त्यद्रिभिः सपवस्वाभिमातिः राजा मेधाभिरीयते पवमानो मनावधि अन्तरिक्षेण यातवे आनगिन्दोषतग्विनङ्गपाम् पोषम् स्वश्व्यम् वहाभगत्तिमूतये आनः सोमसहो जुवो रूपन्नवर्चसे भर पुष्पाणो देववीतये हर्षासो मध्यमत्तमोभिद्रोणानिरोरुवत् सीदच्छेनो न योनिमा अप्साहिन्द्राय वायवे वरुणाय मरुद्भ्याः सोमो अर्षति विष्णवे विषम् तोकाय नो दधदस्मभ्यम् सोम विश्वताः आपवस्वतः सृणम् ये सोमासः परावतिगे अर्वावती सुम्भिरे ये वादशर्यणावती ज आर्जीकेषु कृत्वा सुये मध्ये पस्त्यानाम् ये वाजनेषु पञ्चसु तेनो वृष्टिम् दिवस्पति पवन्तामासु वीर्यम् सुवाना देवास इन्दवः पवते हर्यतो हरिर्गृणानो जमदग्निना हिन्वानो गोरधित्वची प्रशुक्रासो वयोजुवो हिन्वानासो न सप्तयः श्रीणाना अप्सुमृञ्जत तन्त्वा सुतेष्वाभुवो हिन्विरे देवतातये सपवस्वानया रुचा ताते दक्षम् वयो भुवम् वह्नि मध्यावृणीमहे पान्तवापूरुस्पृहम् आमन्द्रमावरेण्यमाविप्रभावानीषिणम् पान्तवापूरुस्पृहम् आरयिमासु चेतुनमासु क्रतो तनूष्वा पान्तवापूरुस्पृहम् पवस्व विश्वचर्षणेऽभिविश्वानि काव्या सखा सखिभ्यगीड्याः ताभ्याम् विश्वस्य राजसि ये पवमानधामनि
प्रतीचीसो मतस्थतुः परिधामा निजानीते त्वं सोमासि विश्वताः पवमानऋतुभिः कवे पवस्वजनयन्निशोभिविश्वा निवार्या सखा सखिभ्य ऊतये तव शुक्रासो अर्चयो दिवस्पृष्ठे वितन्वते पवित्रं सोमधामभिः तवे मे सप्तसिन्धवः प्रशिशं सोमसिस्रते तुभ्यं धावन्ति धेनवाः तसो मया हिधारया सुत इन्द्राय मत्सरः तथा नो अक्षीतिस्रवाः समुत्पादेभिरस्वरन् हिन्वतीः सप्तजामजाः विप्रमाजा विवस्वतः मृजन्ति त्वासमग्रुवो ये जीरावधिष्वणि वेभो यदज्यसेवने पवमानस्य ते कवे वाजिन् सर्गा असृक्षत अर्वन्तो न श्रवस्य वाः अच्छाकोशं मधुश्च्युतमसृघ्रं वारे अव्यये अवावशन्तधीतयाः अच्छा समुद्रमिन्दवोस्तङ्गावो न धेनवाः अग्मन्नृतस्य योनिमा प्रणागिन्दो महेरण आपो अर्षन्ति सिन्धवः यद्गोभिर्वासयिष्यसे अस्य ते दक्षे वयमि यक्षन्तस्तोतयः इन्दो सखित्वमुष्मसि आपवस्वगविष्टगे महेशो मनृचक्षसे इन्द्रस्य जठरे विष महाङ्गासिसो मज्येष्ठ उग्राणामिन्दोजिष्ठः युद्ध्वा सञ्छश्वज्जिगेथ यपुग्रेभ्यश्चिदोजीयाञ्छूरेभ्यश्चिच्छूरतरः पूरिदाभ्यश्चिन्मंहीयान् पुंसो वसूरकेशस्तोकस्य ताता तनूनाम् वृणीमहे सख्याय वृणीमहे युज्याय रघ्न आयूंसि पवस आसुवोर्जमिषञ्चनः आरे बाधस्वदुच्छुना अग्निर्षिः पवमानः पाञ्चजन्यः पुरोहितः तमीमहे महागयम् अग्ने पवस्वस्वपा अस्मे वर्चस्सु वीर्यम् दधद्रयिं मयि पोषम् पवमानो अतिस्थितोऽभ्यर्षति सुष्टुतिम् सूरो न विश्वदर्शतः समर्व्रजान आयुभिः प्रयस्वान् प्रजसे हितः इन्दुरत्यो विचक्षणः पवमानऋतं बृहच्छुक्रं ज्योतिरजीजनत् कृष्णातमांसि जङ्घनत् पवमानस्य जङ्घ्नाथो हरेश्चन्द्रासक्षत जीराजिरशोचिषः पवमानो रथितमशुभ्रेभिः शुभ्रशस्तमः हरिश्चन्द्रो मरुद्गणः पवमानो ज्येष्णवद्रश्मिभिर्वाजसातमः दधत्सोत्रे सुवीर्यम् प्रसूवानगिन्दुरक्षाः पवित्रमत्यव्ययम् पुनानगिन्दुरिन्द्रमा एष सोमो अधित्वतिगमा अङ्क्रीणत्यद्रिभिः इन्द्रं मदायजोहुवत् यस्य ते द्युम्नवत्पयः पवमानाभृतं दिवः तेन नो मृळजीवसे धारयुर्मन्द्रवो ज्येष्ठो अध्वरे पवस्वमं हयद्रायिः त्वं सुतो नृपादनो दधन्वान्मत्सरिन्दमः इन्द्राय सूरिरन्धसा त्वं सुष्वाणो अद्रिभिरभ्यर्षगनिक्रदत् युवन्तं शुष्पामुत्तमम् इन्दुर्हिन्वानो अर्षति तिरोवारा अण्यव्यया
हरिर्वाजमतिक्रदत् इन्दो व्यव्यमर्षसि विश्रवांसि विसौभगा विवाजान्सोमगोमतः आनागिन्दोषतग्विनम् रयिङ्गोमन्तमश्विनम् भरा सोमसहस्रिणम् पवमानास इन्दवस्तिरः पवित्रमाशवाः इन्द्रय्यामेभिराशत रघुभः सोम्यो रस इन्दुरिन्द्राय पूर्व्यः आयुः पवत आयवे हिन्वन्ति सूरवस्रायः पवमानम् वधुष्टुतम् अभिगिरासमस्वरन् अभितानो अजाश्वः कोशायावनियामनि आभक्षत्कन्या आसुनः अयम् सोमः कपर्दिने घृतम् न पावते मधु आभक्षत्कन्या आसुनः अयन्त आघृणे सुतो घृतम् न पावते शुचि आभक्षत्कन्या आसुनः वाचो जन्तुः कवीनाम् पवस्वसो मधारया देवेषु रत्नधा आसि आकलशेषु धावतिश्चेनो वर्म विगाहते अभिद्रोणाकनिक्रदत् परिप्रसोमते ससोसर्जिकलशे सुतः श्येनो न कर्तो अर्षति पवस्वसोममन्दयन्निन्द्राय मधुमत्तमः असर्ग्रम् देववीतगे वाजयन्तो रथायिव ते सुतासो मदिन्तमाः शुक्रावाजमासृक्षत ग्राम्णा तुन्नो अभिष्टोतः पवित्रम् सोम गच्छसि दधः स्तोत्रे सुवीर्यम् एष तुन्नो अभिष्टोतः पवित्रमतीगाहते रक्षोहावारमव्ययम् यदन्ति यच्च दूरके भयम् विन्दति मामिह पवमानविदज्जाहि पवमानस्सो अद्य नः पवित्रेण वितर्षणिः यः पोतादपूनातुनः यत्ते पवित्रमर्चिष्यग्ने विततमन्तरा ब्रह्मतेन पुनीहिनः यत्ते पवित्रमर्चिवदग्ने तेन पुनीहिनः ब्रह्मसवैः पूनीहिनः उभाभ्याम् देवसवितः पवित्रेण सवेन च वाम् पूनीहि विश्वताः त्रिपुष्पम् देव सवितर्वरशिष्ठैः सोमधामभिः अग्ने दक्षैः पुनीहिनः पुनन्तु माम् देव जनाः पुनन्तु वसवोधिया विश्वे देवाः पुनीतमा जातवेदः पुनीहि माः प्रप्यायस्व प्रस्यन्दस्व सोम विश्वेभिरंशुभिः देवेभ्यमुत्तमम् हविः उपप्रियम् पनिप्नतम् युवानमाहुतिवृथम् अगन्मबिभ्रतो नमः अलाय्यस्य परशन्नाशतमापवस्पदेव सोम आकुञ्ची देवदेव सोम तप्पाववानीरध्ये त्रिषीभिः सम्भृतम् रसम् सर्वम् सपूतमश्नातिस्वदितम् मातरिष्वना पाववानीर्यो अध्ये त्रिषीभिः सम्भृतम् रसम् तस्मै सरस्वती दुहे क्षीरम् सर्पिर्मधूरकाम्